नमश्चण्डिकायै ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेश्च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेताशुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः दे अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुराशीतिर्निर्यान्तु सबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौ हृदा मूर्याः कालिकेयास्तथा युद्धाय सज्जा निर्यान्तो आज्ञया तुरिता मम इत्याज्ञाप्यासुरपतिः शुम्भोभैरवशासनः निर्जगाममः सैन्यसहस्रैर्बहुभिरवृतः आयान्तं चिण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वनैः पूरयामासधरणे गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृपा घण्टास्वनेन तान्नादानम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानादापूरितदिङ्मुखा निनादैर्भीषणैः काले जिज्ञे विस्तारिता नना तं निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चिण्डिकां ययुः यस्य देवस्य यद्रूपम् यथाभूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययो हंसयुक्तयुमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणीत्यभिधीयते माहेश्वरी त्रिशूलवरधारिणी महाहिवदया प्राप्ता चन्द्ररेखा विभूषणा कोमारीशक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यनम्बिका गुहरूपिणी तथैव वैष्णवीशक्तिर्गरुडोपरिसंस्थिता शङ्खचक्रगदाशान्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः तिस्साप्याययौ तत्र वाराहीं बिभ्रतीतनुम् नारसिंहीन्द्रसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपा क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्रिगजराजोपरिस्थिता प्राप्ता सहस्रनयना यथाशक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिका ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिकाशक्तिरत्युग्राशिवाशतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन्पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवापतिगर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छथ बलाबले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशिते न यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः वव शुरुद्धतामर्षास्तां सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वथान् चिच्छेदलीलया ध्मा तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती विचरत्तदा। कमण्डलुजलाक्षेप हत वीर्यान् हतौ जसः ब्रह्माणि चाकरोच्छत्रून्येन येन माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुधिरोखप्रवर्षिणः तुण्डप्रहारविध्वस्तादमुष्ट्राग्रक्षतवक्षसः वाराः मूर्त्या न पतमश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्तीमहासुरान् नारसिंहे च च राजो नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्च खादाथ तदा इति मातृगणं क्रुद्धं मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपाये विविधैर्नेशुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां प्रमाणो महासुरः युयुधे सगदा पाणिरिन्द्रशक्त्या महासुरः ततश्चेन्द्रिय स्वभज्रेण रक्तबीजमताडयत् कुलिशेनाः तस्याशु बहुशुश्रावशोणितं योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपाते नक्षतमस्य शिरो यदा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवीसमरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रितमसुरेश्वरम् वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादैत्यः सर्वायै वाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो हस्तेनासञ्चतशोऽसुरा तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिकाप्रा हसत्वरा उवाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेण नेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघानतम् मुखेन काले जगृहे रक्तबीजस्य शोणितं ततो सावा था था वेदा तस्या तस्या वा जघानाथ गदया तत्र चण्डिकां न चास्या वेदानां चक्रे गदा पातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशुश्रावशोणितं यतस्ततस्तद्वक्त्रे डचामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान्महासुराः तांश्च खादाथ चामुण्डा पपोतस्य च शोणितम् देवीशूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघानरक्तबीजं तं चामुण्डा पीतशोणितं सपपातमही पृष्ठे शस्त्रसङ्खसमाहतः नीरक्तश्च महीपादरक्तबीजो महासुरः ततस्ते हर्षमुतुलमवापुस्त्रितशान्नृप तेषां मातृगणो जातो न नर्ता शृङ्मदोद्धतः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये अष्टमः श्रीजगदम्बार्पणमस्तु